श्री सीतारामलक्ष्मणभरतशत्रुघ्नहनुमत्समेत अभयाञ्जनेय स्वामिने नमः। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, नवरत्नखचितसिंहासनं समर्पयामि। स्थानवोर्जे दधातन महेरणाय चक्षते यो पश्यवतमो रथस्तस्य भाजेते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथ आपो जनयथा जनः शुद्धाचमनाचमनीयं समर्पयामि। ॐ सर्वोपचारपूजां समर्पयामि। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। श्री सीतारामलक्ष्मणभरतशत्रुघ्नहनुमत्समेत अभयाञ्जनेय स्वामिने नमः। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, नवरत्नखचितसिंहासनं समर्पयामि। स्थानवोर्जे दधातन महेरणाय चक्षते यो पश्यवतमो रथस्तस्य भाजेते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथ आपो जनयथा जनः शुद्धाचमनाचमनीयं समर्पयामि। ॐ सर्वोपचारपूजां समर्पयामि। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। श्री सीतारामलक्ष्मणभरतशत्रुघ्नहनुमत्समेत अभयाञ्जनेय स्वामिने नमः। ध्यायामि, ध्यानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, नवरत्नखचितसिंहासनं समर्पयामि। स्थानवोर्जे दधातन महेरणाय चक्षते यो पश्यवतमो रथस्तस्य भाजेते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथ आपो जनयथा जनः शुद्धाचमनाचमनीयं समर्पयामि। ॐ सर्वोपचारपूजां समर्पयामि। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने।